कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमान्निकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमान्निकम्। उत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। उत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। मातः समस्त जगताम् मधुकैटवारेः पक्षा विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम्। मातः समस्त जगताम् मधुकैटवारेः पक्षा विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशरचिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले इति शङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथरचिते दयानिधे। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले इति शङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथरचिते दयानिधे। अत्यादिसप्तऋषजस्तमुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि पादाजपादयुगमर्चयितुम् प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम्। अत्यादिसप्तऋषजस्तमुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि पादाजपादयुगमर्चयितुम् प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननाभ्यभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितम् विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननाभ्यभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितम् विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्यनेत्रयुगमुत्तमपञ्चरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्ता सलीलमथकेलिसुखाः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्यनेत्रयुगमुत्तमपञ्चरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्ता सलीलमथकेलिसुखाः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लतनतीरुहनारिकेलपूगद्रुमादिषु मनोहरपालिकानाम् आवादिमन्दमनिलस्तः दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लतनतीरुहनारिकेलपूगद्रुमादिषु मनोहरपालिकानाम् आवादिमन्दमनिलस्तः दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्।